इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म यच्छतु विश्वाहा शर्म यच्छतु मर्माणि ते मर्मणा छादयामि सोमस्त्वा राजा वृतेनानुवस्ताम् पुरोर्परीयो वरुणस्ते कृणोतु जयन्तन्त्वा सुदेवा मदन्तु उदेनमुत्तरान्नयाग्ने घृतेनाहुता रायस्पोषेण आचार्य ने पूछो। प्रजया च बहुं कृधि इन्द्रेमं प्रतरान्नय स जातानामसि समेनं।